Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Dakshinamurti Stotram. Dakshinamurti is regarded to be the personification of the supreme or the ultimate awareness, understanding and knowledge. Dakshinamurti represents Shiva as a teacher of yoga, music and wisdom, offering an exposition of the Shastras. He is worshipped as the god of wisdom and meditation. Rahu Grastadi Vaka Rendu Sadrusho Maya Samachada Nath Sanmatraha Karanopa Samharanato Yobhut Sushupta Puman Praga Swapsamiti Prabodha Samaye Yah Pratyabhi Nyayate Tasmai Sri Gurumurtaye Nama Idam Sri Dakshinamurtaye. Rahu Grastadi Vaka Rendu Sadrusho Maya Samachada Nath Sanmatraha Karanopa Samharanato Yobhut Sushupta Puman Praga Swapsamiti Prabodha Samaye Yah Pratyabhi Nyayate Tasmai Sri Gurumurtaye Nama Idam Sri Dakshinamurtaye. Rahu Grastadivakarendhu Sadrusho Maya Samachadanat Sanmatra Karanopasamharanato Yobhut Sushupta Puman Pragasvapsamiti Prabodha Samaye Yapratyabhignayate Tasmai Sri Gurumurtaye Namayidam Sri Dakshinamurtaye. Balya Dishvapi Jagrada Dishu Tada Sarva Swavastha Swapi Vyarutha Swanu Varta Mana Mahamityantaha Spurantam Sada Swatmanam Prakati Karoti Bhajatam Yo Mudraya Bhadraya Tasmai Sri Guru Murtaye Nama Idam Sri Dakshinamurtaye. Balya Dishvapi Jagrada Dishu Tada Sarva Swavastha Swapi Vyarutha Swanu Varta Mana Mahamityantaha Spurantam Sada Swatmanam Prakati Karoti Bhajatam Yo Mudraya Bhadraya Tasmai Sri Guru Murtaye Nama Idam Sri Dakshinamurtaye. Balyadishvapi Jagradadishu Tada Sarva Swavastha Swapi Vyarutta Svanuvartamana Mahamityantha Spurantam Sada Swatmanam Prakati Karoti Bhajatam Yo Mudraya Bhadraya Tasmai Sri Gurumurtaye Namayidam Sri Dakshinamurtaye. Vishwam Pashyati Karya Karana Taya
स्वस्वामी सम्बन्धतः शिष्याचार्यतया तदैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तदैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तदैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये भूरम्भास्य नलो नीलोम्बर महर्नाथो हिमांशु पुमान् इत्या भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात्परस्माद्विभोः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये भूरम्भास्य नलो नीलोम्बर महर्नाथो हिमांशु पुमान् इत्या भाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात्परस्माद्विभोः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये भूरम्भांस्य नलो नीलोम्बरमहार्नाथो हिमांशु पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत् किञ्चन विद्यते विमृशतां यस्मात्परस्माद्विभोः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्तवे तेनास्य श्रवणात्तदर्थमननाद्दयानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसंहितं स्यादीश्वरत्वं स्वतः सिद्धेत्तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम्
सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्तवे तेनास्य श्रवणात्तदर्थमननाद्दयानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसंहितं स्यादीश्वरत्वं स्वतः सिद्धेत्तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन्स्तवे तेनास्य श्रवणात्तदर्थमननात् ध्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्धेत्तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् इति श्रीमच्छङ्कराचार्य विरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम् इति श्रीमच्छङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद् भवेत् तत्सर्वं क्षम्यतां देव दक्षिणामूर्ति नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व दक्षिणामूर्ति अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष दक्षिणामूर्ति यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव दक्षिणामूर्ति नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व दक्षिणामूर्ति अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष दक्षिणामूर्ति. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.